अस्य श्रीचण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप् छन्दः चामुण्डा देवता सोक्तमातरो बीजम् दिग्बन्ध श्री श्रीजगदम्बा प्रीत्यर्थे जपे विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ यद्गुह्यम् परमम् लोके सर्वरक्षाकरम् नृणाम् यन्नः कस्य चिताख्यातम् ब्रूहि पितामह ब्रह्मोवाच अस्ति गुह्यतमम् विप्रसर्वभूतोपकारकम् देव्यास्तु कवचम् पुण्यम् तच्छृण्ष्व महामुने प्रथमम् शैलपुत्रीति द्वितीयम् ब्रह्मचारिणी तृतीयम् चन्द्रघण्टेति कूष्माण्डेति चतुर्थकम् पञ्चमम् स्कन्दमादेति षष्ठम् कात्यायनीति च सप्तमम् कालरात्रिश्च महागौरीति च अष्टमम् नवमम् सिद्धिदात्री च नवदुर्गा प्रकीर्तिताः ेतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतो विषमे दुर्गे चैव भयार्ता शरणम् गताः न तेषाम् जायते किञ्चिदशुभम् रणसङ्कटे नापदम् तस्य पश्यामि शोकदुःखभयम् नहि यैस्तु भक्त्या स्मृता नूनम् तेषां सिद्धिः प्रजायते ये स्मरन्ति देवेशि रक्षसेता न संशयः तु चामुण्डा वाराही महिषासना ऐन्द्री गज समारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा ईश्वरी वृषवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वा सर्वयोग समन्विता नानाभरणशोभाढ्या नानारत्नोपशोभिता दृश्यन्ते रथमारूढा देव्य क्रोधसमाकुला शङ्खं चक्रम् गदां शक्तिं हलं च मुसलायुधम् खेटकम् तोमरं चैव परशुम् पाशमेव च कुन्तायुधम् त्रिशूलं च शार्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानीथम् देवानां च हिताय वै नमस्तेऽस्तु महारौद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि माम् देवि दुष्प्रेक्षी शत्रूणाम् भयवर्धिनी रक्षतु मामैन्द्री आग्नेयामग्निदेवता दक्षिणेव तु वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद्वायव्याम् मृगवाहिनी उदीच्यां रक्ष कौ वीरी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेदधस्तात् वैष्णवी तथा एवं दश दिशो रक्षे चामुण्डा शववाहना जयामि अग्रतस्थातु विजयास्थातु स्थातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणी चापराजिता शिखा मे द्योतिनी रक्षेतु मूर्ध्नि व्यवस्थिता